श्रुत्वा सर्वेषामपि शास्त्रे प्रवेशाय बुद्धिः विमला भवेत्। तन्निमित्तं शुभारम्भस्य मङ्गलवचनस्य वाचनं कृत्वा अस्मभ्यं एतस्य वर्गस्य शुभारम्भं कर्तुम् अनुमतिसहितं मङ्गलम् आतनोतु इति सादरं शिरीष भेडेसगांवकर महोदय। प्रणमामि। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगत पितरौ वंदे पार्वती परमेश्वरौ। एषः अस्माकं शास्त्र परिचय वर्गः भगवतः ईश्वरस्य कृपया निर्विघ्न रूपेण अग्रे अपि प्रवर्तेत। वर्गस्य आरम्भः यदा जाता तदा प्रथमं सत्रमासीत् न्यायशास्त्रस्य। न्यायशास्त्रम् अनन्तरं मीमांसाशास्त्रम् अनन्तरं सांख्यशास्त्रम्। एतानि त्रीणि शास्त्राणि अत्र वयं श्रुतवन्तः, तस्य परिचयं प्राप्तवन्तः। एतत् चतुर्थं सत्रमस्ति। वयं सर्वे जानीमः यत् संस्कृतभाषा ज्ञानभाषा अस्ति। अस्माकं ऋषिभिः मुनिभिः विकसिता एषा भाषा न केवलं वैज्ञानिकी भाषा परन्तु एषा शास्त्रभाषा अपि अस्ति, ज्ञानभाषा अपि अस्ति। संस्कृतं वयं पठामः, आरम्भे सम्भाषणं पठामः, परन्तु केवलं तदर्थम् एव संस्कृतं पठामः इति न। संस्कृते यद् ज्ञानं वर्तते तद् ज्ञानम् अपि अस्माकं कृते अतीव आवश्यकम्। भाषापठनम् अनन्तरं शास्त्रपठनम् अनन्तरं जीवनशिक्षणम्, एषः सोपानक्रमः अस्ति। अस्माकं ऋषिभिः मुनिभिः एतादृशं शास्त्रम् अस्माकं कृते लिखितमस्ति। न केवलं लिखितं, तैः तेन शास्त्रेण स्वजीवनम् अपि तादृशं घटितं। कश्चन ऋषिः वदति यत् एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः। विश्वे सर्वे जनाः अत्र आगत्य अवगच्छेयुः कथं जीवनीयम्। तादृशं जीवनम् अत्र आसीत्। भारतं विश्वस्य गुरुपदे आसीत्। अध्ययनार्थम् उच्चशिक्षणार्थं सम्पूर्ण विश्वतः युवकाः अत्र आगच्छन्ति स्म। तादृशानि विद्यापीठानि अत्र आसन्। परन्तु सा स्थितिः वर्तमाने नास्ति। पुनः यदि अस्माकं भारतं विश्वस्य गुरुपदे तर्हि तदर्थम् एतादृशं यत् शास्त्रशिक्षणं, भारतीयं जीवनशिक्षणम् अस्माभिः अवश्यम् अवगन्तव्यम्। तदर्थम् एषः शास्त्रपरिचयवर्गः अस्ति। अस्मिन् सत्रे वयं योगदर्शनस्य परिचयं प्राप्नुमः। वस्तुतः साम्प्रतं विश्वे सर्वत्र जनाः
भारतीय संस्कृतिं प्रति, भारतीय ज्ञान विज्ञानं प्रति आकृष्टाः सन्ति। तत्र योगस्यापि काचित् एका महत्त्वपूर्णा भूमिका अस्ति। विश्वे सर्वत्र अधुना आसनानि प्राणायामं जनाः कुर्वन्ति, परन्तु केवलम् आसनं, केवलं प्राणायामः इति एव योगदर्शनं नास्ति। अतः एतादृशं यत् योगदर्शनस्य एतादृशं योगदर्शनम् अस्माभिः अवश्यम् अवगन्तव्यम्। तस्य परिचयं प्राप्तुम् एषः एकः उपक्रमः। तेन साम्प्रतं जनानां मनसि यद् आकर्षणम् अस्ति, विशेषतः अस्मिन् आपत्प्रसङ्गे भारतीय संस्कृतिं प्रति जनाः आकृष्टाः सन्ति। ते योगम् इच्छन्ति, भगवद्गीताम् इच्छन्ति, तदर्थं संस्कृतमपि इच्छन्ति। अतः योगदर्शनस्य परिचयम् अत्र वयं प्राप्नुमः। अहं तदर्थम् अत्र ये उपस्थिताः योगजिज्ञासवः सर्वेषां स्वागतं करोमि, सर्वेभ्यः शुभाशयान् ददामि। तथैव ईश्वरं प्रार्थये यत् एषः अस्माकम् उपक्रमः सर्वेषां कृते लाभाय भवेत्, सफलः भवेत्। प्रणामः। सांख्यं योगं शास्त्रद्वयमपि युगपत् मिलित्वा चलतः। सांख्यशास्त्रे प्रतिपादितानि यानि सूत्राणि तानि सर्वाण्यपि योगशास्त्रेण पूर्त्यै एव तत्र सूत्राणां निर्वचनं कृतमस्ति। सांख्यशास्त्रस्य एकम् अत्यन्तं महत्त्वपूर्णं तत्त्वं केवलम् उल्लेखपूर्वकं येन योगशास्त्रे प्रवेशस्य अस्माकं अनुरागः वर्धेत। सांख्यशास्त्रे बुद्धेः अष्टधर्माः उक्ताः। चत्वारः सात्विक धर्माः, चत्वारः तामसिक धर्माः। सात्विक धर्मे धर्मः, ज्ञानं, वैराग्यम्, ऐश्वर्यम् इति चत्वारि तत्त्वानि उक्तानि। तत्र यत् ज्ञानम् अस्ति, ज्ञानस्य प्रकारद्वयं कपिलमुनिना उक्तमस्ति। ज्ञानं द्विविधं भवति, एकं बाह्यं ज्ञानम्, एकम् आभ्यन्तर ज्ञानम्। बाह्यं ज्ञानं तु वेद पुराण इतिहास नृत्य कला संगीत इत्यादीनां शास्त्राणाम् अध्ययनेन यत् ज्ञानं तद् बाह्यं ज्ञानं, तेन लोकरञ्जनं भवति। परन्तु यत् द्वितीयं ज्ञानं तद् आभ्यन्तर ज्ञानम् अस्ति, तेन ज्ञानेन एव मोक्षस्य प्राप्तिः भवति। तद् ज्ञानं तु अष्टांग योगस्य साधनां कृत्वा एव प्राप्तुं शक्नुमः। अर्थात् योग विहितानि यानि अष्टांगानि सन्ति, तेषाम् अष्टांगानां यदा साधना क्रियते, तस्य ज्ञानं प्राप्यते, तदा एव मोक्षस्य प्राप्तिः भवति। अतः समाजे अपि वयं पश्यामः, बहवः बहुषु शास्त्रेषु निपुणाः योगस्य आत्मनः स्वरूपविषये वदन्ति, परन्तु यदा तेषाम् उपरि, तेषाम् आत्मीयानाम् उपरि किमपि विपत् आगच्छति, तदा ते अपि तादृशमेव स्वकीयं परिचयं यच्छन्ति यत् आत्मनः स्वरूपं न जानन्ति। किमर्थं? केवलं बाह्य ज्ञानम् अस्ति, आभ्यन्तर ज्ञानं यदा भवति तदा एव आत्मनः वास्तविकस्य स्वरूपस्य परिचयः भवति। अतः अद्य आरभ्य यत् योगशास्त्रस्य प्रवेशः भवति, तस्मिन् वयं नितान्तं गूढं तत्त्वमपि अत्यन्त सरलरीत्या अवगन्तुं शक्नुमः, येन अस्माकं विवेकज्ञानस्य द्वारस्य कमलपुष्पस्य यथा दलानि विकसितानि भवन्ति, तथैव अस्माकं बुद्धेः कमलदलानां विकासः भविष्यति। निश्चयेन वयं सांख्ये श्रुतानां तत्त्वानां योगे अभ्यासं कृत्वा विवेकज्ञानमार्गे अग्रे सरामः।
अद्य आरभ्य ये अस्माकं ज्येष्ठाः योगशास्त्रस्य परिचयं कारयिष्यन्ति ते सन्ति श्रीमन्तः प्रताप सिंह महोदयाः। समाजजीवनमेव कुर्वन्तः अध्ययनं समाप्य बहूनि वर्षाणि संस्कृतभारत्याः संघटनमन्त्रीरूपेण क्षेत्रसंघटनमन्त्रीरूपेण कार्यं कृत्वा इदानीं शास्त्राध्ययने निरताः। केन्द्रम् एतेषां हरिद्वारनगरम् अस्ति। योगशास्त्रे विशेषेण अध्ययनं साधना कृता अस्ति एभिः महोदयैः। तान् अहं सादरं प्रार्थये अद्य आरभ्य एतस्य योगवर्गस्य सुष्ठु सञ्चालनं कुर्वन्तु इति अस्माकं सर्वेषामपि शुभकामना। भगवन्तं विश्वनाथं प्रार्थये एषः वर्गः निर्विघ्नं प्रचलेत् इति श्रीमन्तः प्रताप सिंह महोदयाः योगशास्त्रप्रवर्तकाः इदानीम् एतस्मिन् वर्गे। Start video. Video start. सर्वेभ्यो नमो नमः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन यो अपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ध्वनि श्रूयते वा सर्वैः? आम श्रूयते महोदय, श्रूयते। प्रताप महोदय ध्वनि उत्तम अस्ति, उत्तम अस्ति। समीचीनम्। इदानीं योगदर्शनम् एतस्य आरम्भः अद्य क्रियते। तत्र आरम्भे योगशब्दः अस्ति। त्रिधा योगशब्दस्य निष्पत्तिः भवति। प्रथममस्ति दिवादिगणीय धातु युज समाधौ, तस्यार्थः समाधि इति भवति। योगशब्दस्य अर्थः समाधि। द्वितीय धातु चुरादिगणस्य युज संयमने, संयम इति तस्य अर्थः भवति। संयमनं तस्य अर्थः भवति। श्रीमद्भगवद्गीतायां बहुत्र अस्मिन् अर्थे योगशब्दः प्रयुक्तः अस्ति। तृतीयं रुधादिगणीय धातु अस्ति युजिर् योगे, तस्यार्थः योगफलं, यथा पंच धन त्रयम् अष्ट एतादृश योगः। योगशास्त्र विषये वयं चर्चयामः चेत् युज समाधौ इति धातोः निष्पन्नः योगशब्दः, तस्य अर्थः समाधि। योगशब्दस्य अर्थः समाधि इति भवति। महाभारते वदति हिरण्यगर्भः योगस्य वक्ता नान्यो पुरातनः। हिरण्यगर्भः योगस्य आदिवक्ता अस्ति। तत्रापि बहूनां मतमस्ति यत् भगवान् कपिलाचार्य स एव हिरण्यगर्भ नाम्ना उक्ता अस्ति, अथवा भिन्न कश्चित् अन्यः स्यात् हिरण्यगर्भः, परन्तु हिरण्यगर्भः योगस्य आदिवक्ता अस्ति। अनन्तरं तस्य शिष्यः प्रशिष्यः ते तस्य शास्त्रस्य विस्तारं कृतवन्तः। वर्तमान समये अस्माकं पार्श्वे योग
प्रसिद्धा भाष्यकाराः महर्षि व्यासः व्यासभाष्यं प्रसिद्धभाष्यं लभ्यते तस्य उपरि भोजराजः धाराधीश्वर भोजराजः सः राजमार्तण्डवृत्तिं रचितवान् भोजवृत्ति अपि इति नाम्ना अपि प्रसिद्धा एषा वृत्तिः अस्ति वाचस्पतिमिश्रः तत्त्वशारदी नाम्ना टीकां रचितवान् विज्ञानभिक्षु योगवार्तिकं रचितवान् व्यासभाष्ये अन्येऽपि केचन प्रसिद्धा आचार्याः तत्र लिखिताः सन्ति पंचशिखा आचार्य जैगीषव्य वार्षगण्याचार्य व्यास भाष्ये यदा एतेषां मतानि अपि महर्षिणा व्यासेन लिखितानि सन्ति एवं योग दर्शनस्य भाष्यकाराः टीकाकाराः एते केचन सन्ति योग दर्शने चत्वारः पादाः समाधिपादः साधनपादः विभूतिपादः कैवल्यपादः इति आरंभे समाधिपादः तथा आरंभः कृतः अस्ति प्रथमं सूत्रं वदति अथ योगानुशासनम् अत्र अथ शब्दः मंगलवाचकः हाँ अथ शब्दः अधिकारद्योतकः मंगलार्थकश्च इतः आरम्भः भवति योगशास्त्रस्य प्रथम सूत्रतः योगानुशासनं शास्त्र समाप्ति पर्यन्तम् एतस्य अधिकारः अथ च अथ शब्दः मंगलार्थकश्च अपि अस्ति मंगलं सूचयति ग्रन्थस्य आरम्भे मंगलं सूचयति योग शब्दः इति अस्माभिः चर्चितः एव योग युज समाधौ इति धातोः निष्पन्नः योग शब्दः अस्ति तस्मात् योगः इति समाधि अनुशासनम् अनुशिष्यते व्याख्यायते इति अनुशासनम् अनेन व्याख्यानं क्रियते शास्त्रस्य शिक्षणं क्रियते तथा च अस्माकं अनुशासनं भवतु योग शास्त्रे तादृशम् एतत् शास्त्रमस्ति योगशास्त्रं योगशास्त्रस्य इदानीम् आरम्भः क्रियते द्वितीयं सूत्रं वदति योगश्चित्तवृत्ति निरोधः चित्तस्य वृत्तीनां निरोधः इति योगः अस्ति यदा वृत्तीनां निरोधः भवति तदा किमस्ति द्रष्टुः स्वरूपे अवस्थानं भवति द्रष्टा स्वस्य रूपे स्वरूपे एव अवस्थितः भवति तस्य इतस्ततः स्थिति न भवति वृत्ति विषये चर्चा आगता तदा यदा स्वस्वरूपे सः अवस्थितः न भवति द्रष्टा तदा तस्य कीदृशी स्थितिः भवति वृत्तिसारूप्यम् इतरत्र अन्यस्मिन् अन्यस्थितौ यदा सः स्वरूपे अवस्थितः न भवति तदा तस्य वृत्तिभिः सह सारूप्यं भवति वृत्तिसारूप्यं वृत्तयः तु पञ्च वृत्तयः उक्ताः सन्ति ताः क्लिष्टाः सन्ति अक्लिष्टाः सन्ति क्लिष्टाः सन्ति अक्लिष्टाः सन्ति क्लेशं जनयन्ति तादृश्यः वृत्तयः तु क्लिष्टाः सन्ति क्लेशं दूरं कुर्वन्ति तादृश्यः वृत्तयः अक्लिष्टाः सन्ति अग्रे क्लेशानां विषये अपि चर्चा भविष्यति पुनः स्तब्धः जातः वीरमित्र has entered किं करोति वृत्तीनां नामानि उक्तानि सन्ति प्रमाण विपर्यय विकल्प निद्रा स्मृतयः एतः वृत्तयः सन्ति तो प्रमाण वृत्ति विपर्ययः विकल्पः निद्रा स्मृतयः एतः वृत्तयः सन्ति एता
वृत्तयः सन्ति। मध्ये मध्ये आगच्छन्तः सन्ति। तत्र प्रत्यक्षानुमानागमाः प्रमाणानि। अत्र प्रमाणं किम् अस्ति इति शास्त्रे बहु प्रसिद्धम् अस्ति, तस्मात् एतस्य वर्णनं न कृतमस्ति। भोजवृत्तिकारः वदति अविसंवादी ज्ञानं प्रमाणम् इति। यत्र अन्य संशय एव नास्ति, पुनः विसंवादः नास्ति, तादृशं ज्ञानं तस्य नाम प्रमाणम्। अत्रापि सांख्यशास्त्रे यथा उक्तमस्ति, यथा डॉक्टर संजीव महोदयेन उक्तं, सांख्य योगस्य एकः एव नयः अस्ति, एकः एव आधारः अस्ति, स एव आधारः सांख्यशास्त्रस्य योगशास्त्रस्य च। तस्मात् तत्र यथा प्रमाण विषये उक्तमस्ति, प्रत्यक्ष अनुमान आगमाः एते प्रमाणानि सन्ति। प्रत्यक्ष प्रमाणम् इन्द्रियैः संवेद्यं यत् अस्ति, यत् वयम् अनुभवं कर्तुं शक्नुमः इन्द्रियाणां माध्यमेन अथवा इन्द्रियाणां सहायक उपकरणैः अपि, यथा सूक्ष्मदर्शी यन्त्रेण वा दूरदर्शी यन्त्रेण वा तादृशं तो प्रत्यक्षम् अस्ति। अनुमानम् अस्ति, यत्र प्रत्यक्षं तु कर्तुं न शक्नुमः, परन्तु भिन्न भिन्न अनुमानैः तस्य अपि प्रत्यक्षवत् प्रतीति भवति। तथा च आगमाः आप्तवचनं, तादृश एते प्रमाणानि एतानि सन्ति। तो प्रमाण विषये एतावत् वदति। अत्र अविसंवादी ज्ञानं प्रमाणम् इति। विपर्यय मिथ्या ज्ञानम् अतद्रूप प्रतिष्ठम्। मिथ्या ज्ञानं यत् अस्ति तस्य नाम विपर्ययः। मिथ्या ज्ञानं वास्तविक ज्ञानं तत् नास्ति। यथा शुक्ति अस्ति, तत्र रजतः प्रतीति, रजत स्यात् अत्र, तादृशं ज्ञानं विपर्ययः अस्ति, मिथ्या ज्ञानम् अस्ति विपर्ययम्। तृतीयं वदति शब्द ज्ञानानुपाती वस्तु शून्यो विकल्पः। वास्तविकता नास्ति तत्र, परन्तु केवलं शब्द ही ज्ञानं भवति। यथा आकाशे पुष्पाणि आसन् एतादृशं कश्चित् वदति, तर्हि केवलं शब्द ज्ञानानुपाती अस्ति, शब्द ही केवलम् अस्ति, परन्तु वास्तविकता तत्र नास्ति, वस्तु नास्ति, तादृश विकल्पः। अत्र हिंदी भाषा कारणतः बहुवारं विभ्रमः भवति। वयं चिन्तयामः न तथा योगदर्शने तद्वदति वस्तु शून्यः अस्ति, शब्द ही एव केवलं तस्य आभासः इति क्रियते। निद्रा अभाव प्रत्ययालंबना वृत्तिर्निद्रा। यदा अभावः अस्ति तस्मिन् समये अन्याः वृत्तयः न आसन् एव, न सन्ति एव, न भवन्ति एव, तादृशी वृत्ति अस्ति निद्रा। तस्य वृत्तेः यत् आलम्बनं भवति, चित्तं तस्य आलम्बनं करोति वृत्तेः, तस्य नाम निद्रा इति निद्रा अस्ति। स्मृति अपि एका वृत्ति उक्ता अस्ति, अनुभूत विषया असंप्रमोषः स्मृति। यः विषय अनुभूतः अस्माभिः, तस्य असंप्रमोषः, तस्य विस्मरणं न भवति, सा वृत्ति तु स्मृति अस्ति। पुनः पुनः तस्य स्मरणं भवति। एवं संस्कारैः वयं तां स्मृतिं दृढं कर्तुं शक्नुमः। हरि ओम, कश्चित् ध्वनिः आगच्छति? हरि ओम। गतः हाँ गता। हाँ, एवं पंच
विध वृत्तयः उक्ताः सन्ति प्रमाणं विपर्ययः विकल्पः निद्रा स्मृतिश्च। अस्माकं चित्तस्य अनुवर्तनं भवति, यथा यथा वृत्तयः भवन्ति तथैव चित्तस्य स्थितिः भवति। तो चित्तवृत्तीनां निरोधः पूर्वम् उक्तः अस्ति योगशास्त्रे। योगः इति किं? चित्तवृत्तीनां निरोधः। इदानीं वृत्तीनां विवरणं कृतं, वृत्तीनां गणना कृता, वृत्तीनां स्वरूपम् उक्तं। निरोधस्य उपायः इदानीं सूचितः। तत्र वदति अभ्यास वैराग्याभ्यां तन्निरोधः। अभ्यास च वैराग्यं च अभ्यास वैराग्ये ताभ्याम् अभ्यास वैराग्याभ्यां तत् निरोधः भवति। कस्य निरोधः भवति? चित्तवृत्तीनां निरोधः भवति। योगस्य स्वरूपम् उक्तमस्ति, चित्तवृत्तीनां निरोधः अस्ति। योगः वृत्तीनां चर्चा कृता, पञ्चतयः वृत्तयः सन्ति, ताः क्लिष्टाः अपि भवन्ति, अक्लिष्टाः अपि भवितुं शक्नुवन्ति। तो वृत्तीनां निरोधः कथं भवति? अभ्यास वैराग्याभ्यां भवति। अभ्यासस्य विषये उक्तं, तत्र स्थितौ यत्नो अभ्यासः। वृत्तिरहितस्य चित्तस्य स्वरूपनिष्ठा परिणामः स्थिति। चित्तस्य परिणमनं भवति, या चित्तस्य स्थितिः भवति, यदा वृत्तिरहिता सा स्थितिः भवति, चित्तं वृत्तिरहितं भवति, तस्मिन् समये चित्तस्य यादृशः परिणामः भवति, चित्तं यादृशं भवति, तस्य नाम स्थितिः। तस्यां स्थितौ स्थातुं यत्नः, उत्साहः, पुनः पुनः चेतसि तथैव तेनैव रूपेण स्थातव्यम् इति या इच्छा भवति, तस्य नाम अभ्यासः। नाम यदा वृत्तिरहितं चित्तम् अस्ति, तस्मिन् समये चित्तस्य या अवस्था अस्ति, तस्य नाम स्थिति। तस्यां स्थितौ, तस्याम् अवस्थायां स्थातुं पुनः पुनः यः प्रयत्नः अस्ति, यः उत्साहः अस्ति, तस्य नाम अभ्यासः। अभ्यासेन चित्तवृत्तीनां निरोधः भवति। एषः अभ्यासः पुनः पुण्येन तत्र स्थातुम् अस्माकं यत्नः। सः अभ्यासः केवलम् एकवारं कृतः तेन न भवति, पुनः पुण्येन करणीयं भवति। तस्मात् अग्रे तद्विषये वदन्ति, स तु दीर्घकाल नैरन्तर्य सत्कारा सेवितो दृढभूमि। सः अभ्यासः दृढः कथं भवति? दृढभूमि कथं भवति? दीर्घकाल सेवितः। यदा दीर्घकाल पर्यन्तं तस्य आसेवनं भवति, तदा दृढभूमि भवति। निरन्तर्येण आसेवितः भवति, तत्र अन्तररहिततया सेवितः भवति। सः अभ्यासः निरन्तर्येण सत्कारपूर्वकं सः अभ्यासः आसेवितः भवति, तदा दृढभूमि भवति। इति त्रयः बिन्दवः उक्ताः सन्ति। दीर्घकालपर्यन्तम् अभ्यासः, निरन्तर्येण अभ्यासः, सत्कारपूर्वक अभ्यासः यदा भवति, तदा सः अभ्यासः दृढः भवति। नो चेत् पुनः पुनः वृत्तीनाम् उत्थानं भवति। तस्मात् अभ्यासस्य इति त्रयः विषयाः उक्ताः। अग्रे वैराग्यस्य विषये वदति, दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यं चित्तस्य इति शेषभागः एतस्य वाक्यस्य। चित्तस्य दृष्ट अनुश्रविक विषय वितृष्णस्य चित्तस्य वशीकार संज्ञा वैराग्यं। दृष्टाः विषयाः सन्ति, वयं लोके पश्यामः बहवः विषयाः सन्ति। मम एतत् प्राप्ति भवेत्, उत्कर्ष भवेत्,
अमुक कार्यं मम सिद्धं भवेत् एवं सर्वविध दृष्टः विषयाः सन्ति। दृष्टेषु विषयेषु चित्तस्य वशीकारः तस्य नाम वैराग्यम्। तथा च अनुश्रविक विषयाः सन्ति। वेदवाक्येषु स्वर्गप्राप्ति तन्निमित्तम् प्रयत्नः अथवा काम्यकर्माणि तेषाम् उल्लेखः एवं अनुश्रविक विषयाः सन्ति। तो अनुश्रविक विषयेषु अपि यदा वशीकारः भवति चित्तस्य तदा वैराग्यम्। उभयतः यदा वशीकारः अस्ति, दृष्ट विषयेषु वशीकारः, अनुश्रविक विषयेषु अपि वशीकारः यदा चित्तस्य भवति तदा तस्य अवस्थायाः नाम वैराग्यम्। तदा अभ्यासेन वैराग्येण च चित्त वृत्तीनां निरोधः भवति। एतत् वैराग्यम् अस्ति। एतस्य इतोपि अपरा स्थिति उक्ता। सा अपरा स्थिति अस्ति तत् परम्। किं परं वैराग्यं? तत् परं वैराग्यं। किं परं वैराग्यं? पुरुषख्यातेः गुणवैतृष्ण्यम्। पुरुषख्याति द्वारा यत् गुणवैतृष्ण्यं भवति तत् परं वैराग्यम् उच्यते। पुरुषख्याति नाम यदा जगतः, दृश्य जगतः तथा च आत्मनः इति पृथक् पृथक् बोधः भवति। पुरुष विषयकं ज्ञानं भवति। अहं द्रष्टा, आरम्भे उक्तं द्रष्टुः स्वरूपे अवस्थानं। यदा द्रष्टाहम् इति द्रष्टृ इति विषयस्य ख्याति भवति, ज्ञानं भवति, तदा गुणेभ्यः वैतृष्ण्यं भवति। गुणेभ्यः वैतृष्ण्यं भवति। अस्माकं गुणानाम् एव सम्पूर्ण एष किं नाम परिणमनम् अस्ति। प्रकृतितः महाभूतानि यावत् गुणानाम् एव परिणमनम् अस्ति। यदा पुरुषख्याति भवति तदा गुणेभ्यः वितृष्णा भवति। तदा द्रष्टा जानाति यत् सर्वे अपि गुणाः सन्ति, तेषाम् एव सर्वम् आवर्तनम् एतत् प्रचलति, तेषाम् एव परिणमनं प्रचलति। तदा परं वैराग्यं तद् उक्तम् अस्ति। नाम सामान्यतः वैराग्यं दृष्ट अनुश्रविक विषयेषु वितृष्णा। परं वैराग्यं पुरुष ख्याति द्वारा यत् गुणेभ्यः वैतृष्ण्यं भवति। सामान्य विषयेभ्यः वैतृष्ण्यं न, गुणेभ्यः वैतृष्ण्यं भवति। श्रीमद्भगवद्गीतायामपि उक्तं विषया विनिवर्तन्ते निराहारस्य देहिनः। यदा देही भवति तस्य निराहारः भवति। इन्द्रियाणां कृते विषयाः न लभ्यन्ते, तदा शनैः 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 ते विषयाः विनिवर्तन्ते, ततः निवृत्ति भवति। पुरुषं दृष्ट्वा पुरुषख्यातिं प्राप्य पूर्णतया एतस्य रसोऽपि विनिवर्तते। एतस्य तत्र गुणेषु रसः अपि अवशिष्टः न भवति। एवं वैराग्यस्य स्वरूपं वर्णयति। अत्र अग्रिमं सूत्रं किञ्चित् विशिष्टम् अस्ति। वितर्क विचारास्मितानुगमात् संप्रज्ञातः। एवं संप्रज्ञातः स्थितिः भवति अथवा संप्रज्ञात योगः प्राप्तः भवति। कथं? वितर्क विचार आनंद अस्मिता अनुगमात्। अत्र पाठभेदः अपि अस्ति शास्त्रे। केषुचित् पाठेषु वितर्क विचारानंद अस्मिता रूपानुगमात् संप्रज्ञातः इति लिखितमस्ति। इदानीं सांख्यस्य एव नयः योगशास्त्रे अपि अस्ति। तस्मात् एतत् अस्माकं कृते सरलमस्ति। सांख्यशास्त्रं वयं पठितवन्तः, अभ्यसितवन्तः। मूल प्रकृतिः अस्ति। प्रकृतेः तु विकृति महत् अस्ति।
महतः अहंकारः। अहंकारः तु त्रिविधः, सात्विकः, राजसः, तामसश्च। ततः द्विविध सर्गः। मुख्यतः तामस अहंकारात् तन्मात्राणि शब्द, स्पर्शः, रूपं, रसः, गन्धः। ततः स्थूल महाभूतानि आकाशः, वायुः, अग्निः, आपः, पृथ्वी। एवं एकविध सर्गः। द्वितीय सर्गः अस्ति सात्विक अहंकारात् ज्ञानेन्द्रियाणि पञ्च, कर्मेन्द्रियाणि पञ्च, मनः। मनः तु उभय विधा अस्ति, ज्ञानमपि ईक्षणकारणतः कर्माणि अपि तत्र कर्मपि अस्ति। तथा च राजस अहंकारः उभयत्र अस्ति। राजस अहंकारः उभयत्र अस्ति। अत्र इन्द्रियाणां पक्षे अपि अस्ति, तत्र तन्मात्राणां पक्षे अपि अस्ति। यतोहि राजसम् अहंकारं विना तत्र क्रियाशीलता न भवति। अथ च तन्मात्रेषु सात्विकस्यापि कश्चित् भागः अस्ति। हरितवर्णीया काचित् एका रेखा दर्शिता अस्ति तत्र। तस्मात् यतोहि त्रयः गुणाः तत्र सन्ति सर्वेऽपि, तथैव तामस अहंकारस्यापि काचित् कृष्णवर्णीया वक्ररेखा सूचिता दर्शिता अस्ति। ज्ञानेन्द्रियाणि, कर्मेन्द्रियाणि, मनः, तत्रापि तामस अहंकारः विराजते। एवं एतत् सूक्ष्मलोकः। अनन्तरं तन्मात्रेभ्यः आकाश, वायु, अग्नि, आपः, पृथ्वी इति पंच महाभूतानि उक्तानि सन्ति। योग दर्शनस्य टीकाकाराः, व्याख्याकाराः, वृत्तिकाराः, भाष्यकाराः तेषां कथनमस्ति यत् योगस्तु चित्तवृत्ति निरोधः, योगः इति समाधि। समाधि भवति तत्र प्रत्येकस्यां स्थितौ अपि एकाग्रता भवति। कश्चित् सात्विकः एव जना भवतु समाधि निमित्तं, न तथा अन्येषामपि समाधि भवितुं शक्नोति। बहुवारं दृश्यन्ते अपि तादृशाः येषां समाधि यस्यां कस्यामपि स्थितौ ते भवन्ति तत्र भवति। तो योग दर्शनकारस्य कथनं तु अस्ति योगः तु आत्मानं द्रष्टुं, पुरुषः तत्र त्रिकोणे दर्शितः अस्ति पुरुषः, सः तु तस्य परिणमनं नास्ति, द्रष्टा दृश्यमात्रः अस्ति, तस्य अन्यत् परिवर्तनं नास्ति। एवं आत्मख्याति निमित्तं योगः यदा द्रष्टा तदा द्रष्टु स्वरूपे अवस्थानं भवति, तन्निमित्तं वयं प्रयत्नं कुर्मः। परन्तु योगः भवति तस्य क्रमः अस्ति। तत्र वदति वितर्क अनुगमात्, वितर्क अनुगमन माध्यमेन तादृशः यः योगः भवति अथवा तादृशी समाधि भवति, संप्रज्ञाता समाधि भवति, तत्र वितर्क अनुगमात् भवति। कथं भवति? तत्र द्रष्टा योगी योगाभ्यासकः तो पुरुष ख्याति पर्यन्तं ज्ञातुम् इच्छति, परन्तु प्रथम स्तरे तस्य स्थूल महाभूतानां विषये समाधि भवति, तत्र तस्य एकाग्रता भवति। स्थूल महाभूतानां रूपपर्यन्तं सः गन्तुं शक्नोति, तादृश पर्यन्तमेव तस्य गति भवति। तस्मात् तस्य वितर्क अनुगता समाधि सा अस्ति। एषा यदा स्थूल महाभूतानां यावत् तस्य समाधि भवति, आकाश, वायु, अग्नि, आप, पृथ्वी अतः एका चतुरस्र लघु दर्शिता अस्ति, तत्र पर्यन्तं यदा तस्य हरि ओम। प्रायः तत्र नेट् कार्यं न करोति। आम्, स्थान परिवर्तनं करणीयं किञ्चित्।
तो एवं वितर्क अनुगत एषा समाधि अस्ति। इतः सूक्ष्म स्तरं वयं प्रविशामः, नाम योगी प्रविशति, वयं तु न प्रविशामः, तदा तन्मात्राणां विषयकं स्पष्टता भवति, कर्मेन्द्रियाणां विषय स्पष्टता भवति, मनसः विषय स्पष्टता भवति। इतः करोतु। ज्ञानेन्द्रियाणां मूल स्वरूपं तत्र अभिमानी देवता इति वक्तुं शक्नुमः, तेषां विषय स्पष्टता भवति, सा तु विचारानुगता समाधि अस्ति। यदा अहंकार विषयकं, नाम एतेषां मूलं तु अहंकारः अस्ति, एतेषां प्रकृति अहंकारः अस्ति, सात्विक राजसः तामसः अहंकाराणां कथं परिवर्तनं भवति, परिणमनं भवति, तद्विषयकं यदा ज्ञानं भवति, तदा स्थूल महाभूतेभ्यः वयं उपरि प्रगतिं कृतवन्तः, सूक्ष्म तत्त्वेभ्यः अपि अन्तरं प्रविष्टवन्तः, तदा एषा तु आनन्दानुगता संप्रज्ञात समाधि। आनन्दानां तदा योगी तस्याम् अवस्थायाम् आनन्दम् अनुभवति। तदा बाह्य वितर्कः नाम स्थूल महाभूतानां दर्शनं न करोति, न तद् विषये चिन्तयति, सूक्ष्म विचार जगति यत्किमपि अस्ति तद्विषयकम् अपि न चिन्तयति, तस्य विचार वैशारद्यं भवति, तदा सः आनन्दितः भवति। परन्तु तस्याम् आनंद स्थितौ अपि तस्य अहम् आनन्दम् अनुभवामि इति भावः तु भवति एव, अहं कारणतः अहम् आनन्दम् अनुभवामि, एषा आनन्दानुगता समाधि अस्ति। ततः अपि इतः अधिका तस्य प्रगति भवति, तदा अस्मि इति अस्मिता मात्रम् वितर्क अनुगता, विचारानुगता, आनंदानुगता, अस्मिता अनुगता समाधि अस्ति। अग्रिमे वदति वितर्क विचार आनंद अस्मिता अनुगता संप्रज्ञातः इति समाधि अस्ति। एतद् विषये योग सूत्रकारः, योग दर्शनकारः वदति, विराम प्रत्ययाभ्यास पूर्वः संस्कार शेषो अन्यः। अन्यः कश्चित् संप्रज्ञातः योगः इतोपि अस्ति। कः सः योगः अस्ति? यदा अभ्यासः दृढः भवति, यस्मात् पूर्वम् अभ्यासः कृतः अस्ति तादृशः, तथा तस्य अभ्यासस्यापि विरामस्य प्रत्ययः यदा मनसि भवति, यदा मस्तिष्के भवति, सः संप्रज्ञात योगः तु अन्यः अस्ति। नाम सः असंप्रज्ञात योगः, असंप्रज्ञात समाधि इति उक्ता अस्ति। तेन संप्रज्ञातः समाधि तु चतुर्विधा, विकल्प, वितर्क विचार आनंद अस्मितानुगता, तथा च एतेभ्यः अपि अन्यः अस्ति, स तु असंप्रज्ञात योग अथवा असंप्रज्ञात समाधि अस्ति। विरामस्य प्रत्यय, विरामस्य एव चेतसि यः आभासः अस्ति, इदानीं विरामः जातः, ततः पूर्वम् अभ्यासः अस्माकं सिद्धः। महोदय, राकेश मेघवाल महोदय किमपि वदति? मध्ये चर्चा मास्तु। हरि ओम्।
अस्तु महोदय। मध्ये चर्चा मास्तु इदानीं सः यद् अनुवर्तयामहे। अग्रे भव प्रत्ययो विदेह प्रकृति लयानाम् इति अस्ति। भव प्रत्ययः अस्मिन् लोके जन्म एव कारणमस्ति। कस्य कारणमस्ति? समाधेः कारणमस्ति। केषां? विदेह प्रकृति लयानाम्। किञ्चित् पुनः पृष्ठतः गच्छामः। अत्र स्क्रीन् मध्ये पश्यामः। तत्र वितर्क विचार आनंद अस्मिता अनुगमात् इति सूत्रे वयं दृष्टवन्तः। यदा स्थूल महाभूतेषु समाधि भवति सा वितर्क अनुगता समाधि। यदा विचार अनुगता सूक्ष्मेषु तन्मात्रेषु कर्मेन्द्रियाणां मूल रूपेषु मनसः रूपे तथा च ज्ञानेन्द्रियाणाम् इंद्रिय अभिमानी स्थानेषु भवति सा तु विचारानुगता अस्ति। अनन्तरं ततोपि सूक्ष्म स्तरं प्रविशामः। यदा गुणानां साक्षात्कारः भवति, तन्मात्राणाम् इन्द्रियाणां च साक्षात्कारः भवति, महाभूतानां साक्षात्कारः भवति, तदा सा स्थिति विदेह स्थिति इति वृत्तिकारः भोजराजः वदति। सा तु विदेह स्थिति अस्ति। यदा योगी तत्र पर्यन्तं संयमं करोति, तस्यां समाधि स्थितौ भवति, तदा केचन योगिनः विचारयन्ति इदानीम् एतावत् पर्यन्तम् अस्माभिः सर्वं प्राप्तं। तत्र तस्यां स्थितौ पुरुषस्य आभासः तु चेतसि भवति, चित्ते पुरुषस्य अपि आभासः आगच्छति, बाह्य विषयेभ्यः निवृत्ति भवति, आनन्दम् अनुभवति। तदा तस्यां स्थितौ योगी विदेह अवस्थायां भवति। ते विदेह योगिनाः सन्ति। विदेह योगिनां व्यास महर्षि वदति तेषाम् अपि कैवल्य सदृशी स्थिति भवति दीर्घकालं यावत् इति। देव कोट्यां ते भवन्ति न उच्च लोकेषु तेषां स्थिति भवति दीर्घकालं यावत् कैवल्य सदृशम् एव आनन्दं ते अनुभवन्ति। परन्तु तस्य कालः न्यूनः कैवल्यात्। अनन्तरं ते पुनः मर्त्यलोकम् आगच्छन्ति। ते पुनः मनुष्य रूपेण जन्म प्राप्नुवन्ति। तथैव विदेहावस्थायाः उपरि येषां स्थितिः आगता, ये तु प्रकृतिलयाः योगिनः सन्ति, तेषां तु महत्पर्यन्तं स्थितिः जाता, महतः साक्षात्कारः अपि जाता, पुरुषस्य अपि आभासः जाता। तदा तेषां तत्रैव अवस्थितिः भवति। इतः परं चित्तस्य यत् परिणमनं स्वकारणे लय अस्ति तत् न जातम् अस्ति। तस्मात् कैवल्य स्थितिः तु न प्राप्ता, परन्तु योगस्य उच्च स्थितिः तु प्राप्ता एव। ते प्रकृतिलयाः योगिनः इति गणिताः सन्ति। तादृशानां विदेहानां नाम अहंकार पर्यन्तं ये गता तथा च महत्पर्यन्तं ये गता, ये तेषां स्थिति विदेह प्रकृतिलय इति योगिनां स्थिति उक्ता अस्ति। तेषाम् अस्मिन् लोके पुनः जन्म अभवत् मनुष्य रूपेण। तदा तेषां तु अत्र जन्म अभवत् तदेव मुख्य कारणमस्ति। शीघ्रमेव ते योग मार्गे प्रवृत्ता भवन्ति। तेषां कृते अन्य साधनानां बहु आवश्यकता न भवति। पूर्व जन्मनां पूर्वकृत अभ्यासस्य संस्काराः जागृताः भवन्ति। तदा ते शीघ्रं योग मार्गे अग्रे प्रगतिं कुर्वन्ति। तस्य नाम अस्ति भव प्रत्ययाः विदेह प्रकृति लयानाम्।
एवं विदेहानां च प्रकृतिलयानां च योगिनां तु भव प्रत्ययः अस्ति। श्रीमद्भगवद्गीता अपि वदति योगिनामेव कुले भवति जन्म धीमताम्। तादृशानां योगिनामेव कुले जन्म भवति धीमताम्। तत्र ते पुनः तत्र बुद्धिसंयोगं प्राप्नुवन्ति। पूर्वजन्मनाम् अभ्यासबलेन ते अग्रे शीघ्रं प्रगतिं कुर्वन्ति। एवं विदेह प्रकृति लयानां विषये उक्तम्। इतरेषां का स्थितिः भवति? ये तु विदेह प्रकृति लयाः न सन्ति, अन्ये जनाः सन्ति, योग मार्गे ये प्रवृत्ताः सन्ति, येषाम् इच्छा अस्ति, तेषां कृते उक्तम् अस्ति श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् अन्येषां विदेहे प्रकृति लयेभ्यः ये अन्ये सन्ति तेषां स्थितिः भवति श्रद्धा इति वदति। यदा श्रद्धा भवति तेषां तन्निमित्तम् एव ते प्रयत्नं कुर्वन्ति। वीर्य नाम अतीव एकाग्रतया तत्र प्रयत्नं कुर्वन्ति। पुनः ये ते अनुभवं प्राप्तवन्तः तेषां स्मृति पुनः पुनः भवति। हाँ, एतावत् वयं प्राप्तवन्तः, एतावत् वो अस्माकं प्रगति जाता, तस्य स्मृति भवति। समाधिनाम् एकाग्रता यदा तेषां भवति तथा च प्रज्ञा भवति। तादृशानां तु इतरेषां योगमार्गे एवं प्रवृत्तिर्भवति। तत्रापि उक्तं तीव्र संवेगानाम् आसन्नः। यदा तेषां संवेगाः भवति, तेषां भावनाः अतीव तीव्रा भवति, तर्हि आसन्नः शीघ्रमेव योगः तेषां सिद्धः भवति। नाम समाधि स्थितिः तेषां शीघ्रम् आगच्छति। तादृशा तीव्र संवेगाः ये सन्ति, येषां संवेगाः तीव्राः सन्ति, तेषाम् आसन्नः समीपमेव भवति योगः। नाम शीघ्रं ते योगं प्राप्नुवन्ति, समाधि अवस्थां प्राप्नुवन्ति। तत्र अपि संवेगाः तु त्रिविधा उक्ताः सन्ति। मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः। येषां मृदु संवेगाः सन्ति, मध्य संवेगाः सन्ति, अधिमात्र संवेगाः सन्ति, तेषां तु इतोपि विशेषः स्थितिः भवति। मृदु संवेगाः सन्ति तेषां सामान्य स्थितिः भवति। यदा मध्य संवेगाः सन्ति तेषां प्रगति वेगेन भवति। अधिमात्रम् एतत् एव कार्यं करणीयमस्ति, अन्यत् किमपि न करणीयमस्ति। यत्किमपि भवतु, मया तु एषा स्थितिः प्राप्तव्या एव। यदि तादृशा संवेगाः अधिमात्र संवेगाः भवति तर्हि इतोपि तेषां स्थितिः विशेषः भवति। तो अद्य वयम् एतावत् पर्यन्तं किञ्चित् दृष्टवन्तः योग दर्शन विषये। समाधिपादे आरम्भतः वयं दृष्टवन्तः योगः इति योग शब्दः समाधि अर्थे अस्ति। योग शब्दः अत्र अस्मिन् शास्त्रे चित्तवृत्तीनां निरोधः अस्ति योग शब्दः योगः। तो तदा द्रष्टा स्वरूपे अवस्थितः भवति, नो चेत् वृत्ति सारूप्यं भवति। तस्य वृत्तयः पञ्चतयः गणिताः सन्ति, प्रमाण विपर्यय विकल्प निद्रा स्मृति। तत्र एकैकस्यापि उल्लेखः अपि कृतः। तथा च वृत्तीनां निरोध निमित्तम् उपायः अपि सूचिता। अभ्यास वैराग्यम्, अभ्यासं वैराग्यं च। अभ्यासः यदा निरुद्धचित्तस्य स्थितिः भवति, वृत्तिभ्यः निरुद्धं भवति, तदा या तस्य अवस्था भवति, यः परिणामः भवति, तस्य नाम स्थितिः। तत्र निमित्तमेव प्रयत्नः, पुनः पुनः तत्रैव स्थितिः निमित्तम् यत्नः अस्ति, तस्य नाम अभ्यासः। अभ्यासः तो यदि दीर्घकाल पर्यन्तं निरन्तर्येण सत्कारा सेविता भवति, तदा अभ्यासः दृढः भवति। चित्तस्य सा एव स्थितिः तत्रैव तिष्ठति। एवं वैराग्य विषये वयं दृष्टवन्तः। दृष्ट विषयेषु अनुश्रविक विषयेषु, दृष्टा नाम लौकिका ये विषया, अनुश्रविकाः वेदवाक्येषु ये भिन्न भिन्न फलानि यानि उक्तानि सन्ति, अमुक कर्मणः अमुक फलम् अस्ति,
तादृश अनुश्रविक विषय अस्ति तेषु अपि वितृष्णा भवति चित्तस्य तदा तस्य नाम वैराग्यम्। परन्तु एतत्तु सामान्य वैराग्यम् अस्ति। परम वैराग्यं किमस्ति? यदा पुरुषख्याति भवति तदा गुणेभ्यः अपि व्यतृष्ण्यं भवति, तस्य नाम परम वैराग्यम्। एवं अभ्यास वैराग्यं भवति, तेन निरोधः भवति। यदा तत्र चतस्रः स्थितयः उक्ताः सन्ति, समाधयः उक्ताः सन्ति, संप्रगात योगः उक्तः अस्ति, वितर्कानुगत, विचारानुगत, आनन्दानुगत, अस्मितानुगत, एवं एतेषां विषये उक्तम् अस्ति। पुनः अन्यः यस्य अभ्यासः तु पूर्वमेव कृतः अस्ति, अभ्यासं कृत्वा पुनः विरामस्य एव प्रत्ययः उत्पन्नः, तत्र तादृशः संस्कारः यस्य अस्ति सः समाधि सः योगः तु अन्य अस्ति, नाम असंप्रज्ञातः अस्ति। एतत् योगः एषः नाम एकः संप्रज्ञात असंप्रज्ञात योगः विदेह प्रकृति लयानां सहजं भवति। ते अस्मिन् जन्मनि मनुष्य रूपेण आगतवन्तः, योगिनां कुले आगतवन्तः, तेषां सहज रूपेण तत्र प्रवृत्ति भवति। तेषां योगः भवप्रत्यय कारणतः सिद्धः अस्ति। अन्येषां श्रद्धा वीर्य स्मृति समाधि पूर्वकम् अस्ति। अद्य एतावदेव। अत्रैव विरामं स्वीकुर्मः। अद्य आम्। चित्तारम्भे